प्रातस्मरामि ललिता वदनारविन्दम् बिम्बाधरं मृदुलमौक्तिकशोभिलासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रादर्भजामि ललिता भुजकल्पवल्लीं रत्नाङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेक्षु चापकुसुमेषु शृणीर्दधानां प्रातर्नमामि ललिता चरणारविन्दम् भक्तेश्च दाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यम् प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्त्य वेद्य विभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थिति हेतुभूतां विश्वेश्वरीं निगमवां मनसाति दूरां प्रातर्वदामि ललिते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीसाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठते प्रभाते तस्मै ददाति ललिता झटिते प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् विमलसौख्यमनन्तकीर्तिम्।